ब्रह्मेन्द्ररुद्रमरुदर्ककिरीटकोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुचसरोरुहराजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारदावदहनाकुलभीकरोरु ज्वालावलीभिरतिदग्धतनूरुहस्य त्वत्पादपद्मसरसीं शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रझषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोरमगाधमूलम् सम्प्राप्य दुःखशतसर्पसमाकुलस्य दीनस्य देव कृपया पदमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारभीकरकरीन्द्रकराभिघात निष्पीड्यमानवपुषः सकलार्तिनाश प्राणप्रयाणभवभीतिसमाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसर्पविषदिग्धमहोग्रतीव्र दंष्ट्राग्रकोटिपरिदष्टविनष्टमूर्तेः नागारिवाहनसुधाब्धिनिवासशौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्मशाखायुतं करणपत्रमनङ्गपुष्पम् आरुह्य दुःखफलिनं पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागरविशालकरालकाल नक्रग्र।